पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तु ते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशनः सकलविद्यां कुरुमे देवरामदूतनोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरमे देवरामदूतनः पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाश सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाश सकलविद्यां कुरमे देवरामदूतनः जाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुर्मे देवरामदूत नमोस्तुते पूजाय मे देव पूज्याय वायुपुत्राय वातोषविनाशलविद्यां कुरु मे देवरामदूत नमोऽस्तु पूज्याय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्या पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरु मे देवरामदूत नमोऽस्तु ते पूज्याय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरु मे देवरामदूत नमोऽस्तु पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुधे सकलविद्यां कुरु मे देवरामदूत नमोऽस्तु ते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूतनमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरोमि देवरामदूत नमोस्तु ते पूजाय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशलविद्यां कुरु मे देवरामदूतनमोऽस्तु ते पूज्याय वायुपुत्राय वाग्दोषविनाश सकलविद्यां कुरु मे देव पूजाय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरमे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत ते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तु पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाश सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाश सकलविद्यां कुरु मे देवरामदूत पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तु पूजाय वायुपुत्राय वाग्दोषविनाशं सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाश न सकलविद्यां कुरु मे देवरामदूत नमोऽस्तु ते पूज्याय वायुपुत्राय वाग्दोषविनाश सकलविद्यां कुरमे देवरामदूत नमोऽस्तु पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुर्मे देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाश सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरु मे देवरामदूत पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तु ते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तु ते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुर्मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरुमे देवरामदूत नमोऽस्तु ते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरमे देवरामदूत नमोऽस् पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरमे देवरामदूत पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तु पूजाय वायुपुत्राय वाग्दोषविनाशं सकलविद्यां कुर्मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तु ते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषं we य वाग् सकलविद्यां कुरु मे देवरामदूत नमोऽस्तु पूजाय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरु मे देवरामदूत नमोऽस्तु पूजाय वायुपुत्राय वाग्दोषविनाशलविद्याङ्गुरमे देवरामदूतनमोऽस्तु ते दे पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलवि पूजाय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशन सकलविद्यां कुरु मे देवरामदूत पूज्याय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशं सकलविद्यां कुर्मे देवरामदूतनमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाश नकलविद्यां कुरु मे देवरामदूत नमोस्तु पूज्याय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरु मे देवरामदूत पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरुमि देवरामदूत नमोऽस्तुते पूजाय वायुपुत्राय वाग्दोषविनाशन् सकलविद्यां कुरोमि देवरामदूत नमोस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाश न सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते पूज्याय वायुपुत्राय वाग्दोषविनाशः सकलविद्यां कुरु मे देवरामदूत नमोऽस्तुते